पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। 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 पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्।
पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम् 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 पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम्
पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम्
पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। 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 पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्।
पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम् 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 पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरम् तं केतुं प्रणमाम्यहम्
पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। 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 पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्।
पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्।
पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् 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 पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्
पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् पलाशपुष्पसङ्काशम् तारकाग्रहमस्तकम् रौद्रं रुद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्